जगज्जालपालं कनत्कण्ठमालं शरच्चन्द्रपालं महादैत्यकालं नभो नीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहं सदाम्भोदिवासं पुष्पहासं जगत्सन्निवासं सतादित्यभासम् गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसत् भजेहं। भजेऽहं भजेऽहम् रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारम् चिदानन्दरूपं मनोज्ञस्वरूपं धृतानेकरूपं भजेऽहं भजेऽहम् जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेहं भजेहं कृतां नायगानं गगादीशयानम् विमुक्तेर्निदानं हरारातिमानम् स्वभक्तानुकूलं जगद्वृक्षमूलम् निरस्तादशूलं भजेऽहं भजेऽहं समस्तामरेशं द्विरेफाभकेशं जगद्बिम्बलेशं हृदाकाशवेशं सदा दिव्यदेहं विमुक्ताखिलेऽहम् भजेहं भजेऽहं भजे सुराली सुरालीबलिष्ठं त्रिलोकी वरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं भवाम् भोधितीरं भजेहं भजेऽहम् रमा वामभागं तलालग्ननागम् कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैस्सम्परीतं गुणौघैरतीतं भजेहं भजेहम्